हर घटना, हर चीज का समय तय है। आप कहीं भी स्वयं नहीं पहुंचते हो, पहुंचाए जाते हो। भाग्य का पूरा खेल आप नहीं, स्वयं श्री गणेश खेल रहे हैं। नमो भगवते वासुदेवाय। भाग्य को प्रबल करने के लिए भाग्य के दाता श्री गणेश को प्रसन्न करो। इस स्तुति की रचना दंभासुर नाम के राक्षस ने की थी। इसका वर्णन मुद्गल पुराण में मिलता है। इस स्तुति से भगवान गणेश इतने प्रसन्न हुए कि फलश्रुति में उल्लेख कर दिया, हे दंभासुर, तुमने जो यह स्तोत्र बनाया है वह मुझे अत्यंत प्रसन्न करने वाला है। जो इसे पढ़े या दूसरों से पढ़वाए वह सब प्रकार के सुखों को प्राप्त करेगा। यह स्तोत्र पुत्र, पौत्र, पत्नी, धन और अन्न समृद्धि देने वाला होगा। यह रोग, दुख और सभी विपत्तियों का नाशक है। जो व्यक्ति इस स्तोत्र को दिन में त्रिकाल पाठ करेगा वह अत्यंत रूप से मुझे प्रिय हो जाता है। ऐसे अनसुने और दुर्लभ स्तोत्र हम आपको सुनाते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य करें। भाग्य की प्रबलता के लिए स्तोत्र को अंत तक पूरा सुनें और स्तोत्र पूर्ण कर गणपतये नमः कमेंट करना न भूलें। ऐसी दिव्य और गुप्त स्तुति अपने संबंधी जनों तक अवश्य पहुंचाएं, इसे शेयर अवश्य करें। आइए सुनते हैं दंभासुरकृत श्री गणेश स्तुति। ॐ अथ दंभासुरकृता श्री गणेश स्तुतिः। दंभासुर उवाच। नमस्ते ब्रह्मरूपाय ब्रह्माकार शरीरिणे ब्रह्मणे ब्रह्मदात्रे च गणेशाय नमो नमः। नमस्ते त्रिदशेशाय दैत्यदानवपाय च सर्वत्र योगरूपाय भावहीनाय ते नमः। सिद्धिबुद्धिपते तुभ्यं नमः सिंहध्वजाय च गणानां पतये तुभ्यं हेरम्बाय नमो नमः। एकदन्ताय देवाय ह्यनन्ता विभवाय ते विघ्नेशाय महाविघ्न नाशनाय नमो नमः। अपार गुणधाराय दैत्यदानवमर्दिने मनोवाणीमयायैव सर्वरूपाय ते नमः। मनोवाणीविहीनाय योगिभ्यो योगदायिने योगाय योगनाथाय विश्वपाय नमो नमः। मायाधाराय मायायाश्चालकाय नमो नमः। मायाहीनाय सर्वत्र समभावधराय ते अव्यक्ताय नमस्तुभ्यं व्यक्तिमूलधराय च निर्मोहाय समोहाय लम्बोदर नमो नमः। यं स्तोतुं न समर्थाश्च वेदाः साङ्गा महर्षयः योगीन्द्रा ब्रह्म विष्णुवाद्यास्तं किं स्तौमि परात्परम् इत्युक्त्वा पतितः पृथ्व्यां दम्भो भक्ति समन्वितः तमुत्थाप्य गणाधीश ऊचिवान् भक्तिभावितः। गणेश उवाच। त्वया दम्भ कृतं स्तोत्रं मम सन्तोषवर्धनं यः पठेत् पाठयेत् तद्वा स सर्वं सुखमाप्नुयात्। पुत्रपौत्रकलत्रादि धनधान्यप्रदं भवेत्। आधिव्याधिहरं चैव सर्वोपद्रवनाशनम् एककालं द्विकालं वा त्रिकालं सततं तथा यः पठेत् स नरोऽत्यन्तं मम प्रीतिकरो भवेत्। त्वां हन्तुं क्रोधसंयुक्त आगतोऽहं न संशयः अधुना शरणं यातस्ततो हन्मि न निश्चितम्। वरं वरय मत्तस्त्वं यत्त्वच्चित्ते स्थितं परम् स्तोत्रेण भक्तिभावेन सन्तुष्टोऽहं ददामि ते। दंभासुर उवाच। नमस्ते ब्रह्मरूपाय ब्रह्माकार शरीरिणे ब्रह्मणे ब्रह्मदात्रे च गणेशाय नमो नमः। नमस्ते त्रिदशेशाय दैत्यदानवपाय च सर्वत्र योगरूपाय भावहीनाय ते नमः। सिद्धिबुद्धिपते तुभ्यं नमः सिंहध्वजाय च गणानां पतये तुभ्यं हेरम्बाय नमो नमः। एकदन्ताय देवाय ह्यनन्ता विभवाय ते विघ्नेशाय महाविघ्न नाशनाय नमो नमः। अपार गुणधाराय दैत्यदानवमर्दिने। मनोवाणीमयायैव सर्वरूपाय ते नमः। मनोवाणीविहीनाय योगिभ्यो योगदायिने योगाय योगनाथाय विश्वपाय नमो नमः। मायाधाराय मायायाश्चालकाय नमो नमः। मायाहीनाय सर्वत्र समभावधराय ते अव्यक्ताय नमस्तुभ्यं व्यक्तिमूलधराय च निर्मोहाय समोहाय लम्बोदर नमो नमः। यं स्तोतुं न समर्थाश्च वेदाः साङ्गा महर्षयः योगीन्द्रा ब्रह्म विष्णुवाद्यास्तं किं स्तौमि परात्परम् इत्युक्त्वा पतितः पृथ्व्यां दम्भो भक्ति समन्वितः तमुत्थाप्य गणाधीश ऊचिवान् भक्तिभावितः। गणेश उवाच त्वया दम्भ कृतं स्तोत्रं मम सन्तोषवर्धनम् यः पठेत् पाठयेत् तद्वा स सर्वं सुखमाप्नुयात् पुत्रपौत्रकलत्रादिधनधान्यप्रदं भवेत्। आधिव्याधिहरं चैव सर्वोपद्रवनाशनम् एककालं द्विकालं वा त्रिकालं सततं तथा यः पठेत् स नरोऽत्यन्तं मम प्रीतिकरो भवेत्। त्वां हन्तुं क्रोधसंयुक्त आगतोऽहं न संशयः अधुना शरणं यातस्ततो हन्मि न निश्चितम्। वरं वरय मत्तस्त्वं यत्त्वच्चित्ते स्थितं परम् स्तोत्रेण भक्तिभावेन सन्तुष्टोऽहं ददामि ते। दम्भासुर उवाच नमस्ते ब्रह्मरूपाय ब्रह्माकार शरीरिणे ब्रह्मणे ब्रह्मदात्रे च गणेशाय नमो नमः। नमस्ते त्रिदशेशाय दैत्यदानवपाय च सर्वत्र योगरूपाय भावहीनाय ते नमः। सिद्धिबुद्धिपते तुभ्यं नमः सिंहध्वजाय च गणानां पतये तुभ्यं हेरम्बाय नमो नमः। एकदन्ताय देवाय ह्यनन्त विभवाय ते विघ्नेशाय महाविघ्ननाशनाय नमो नमः। अपार गुणधाराय दैत्यदानवमर्दिने मनोवाणीमयायैव सर्वरूपाय ते नमः। मनोवाणीविहीनाय योगिभ्यो योगदायिने योगाय योगनाथाय विश्वपाय नमो नमः। मायाधाराय मायायाश्चालकाय नमो नमः। मायाहीनाय सर्वत्र समभावधराय ते अव्यक्ताय नमस्तुभ्यं व्यक्तिमूलधराय च निर्मोहाय समोहाय लम्बोदर नमो नमः। यं स्तोतुं न समर्थाश्च वेदाः साङ्गा महर्षयः योगीन्द्रा ब्रह्म विष्णुवाद्यास्तं किं स्तौमि परात्परम् इत्युक्त्वा पतितः पृथ्व्यां दम्भो भक्ति समन्वितः तमुत्थाप्य गणाधीश ऊचिवान् भक्तिभावितः। गणेश उवाच त्वया दम्भ कृतं स्तोत्रं मम सन्तोषवर्धनम् यः पठेत् पाठयेत् तद्वा स सर्वं सुखमाप्नुयात् पुत्रपौत्रकलत्रादिधनधान्यप्रदं भवेत्। आधिव्याधिहरं चैव सर्वोपद्रवनाशनम् एककालं द्विकालं वा त्रिकालं सततं तथा यः पठेत् स नरोऽत्यन्तं मम प्रीतिकरो भवेत्। त्वां हन्तुं क्रोधसंयुक्त आगतोऽहं न संशयः अधुना शरणं यातस्ततो हन्मि न निश्चितम्। वरं वरय मत्तस्त्वं यत्त्वच्चित्ते स्थितं परम् स्तोत्रेण भक्तिभावेन सन्तुष्टोऽहं ददामि ते। दम्भासुर उवाच नमस्ते ब्रह्मरूपाय ब्रह्माकार शरीरिणे ब्रह्मणे ब्रह्मदात्रे च गणेशाय नमो नमः। नमस्ते त्रिदशेशाय दैत्यदानवपाय च सर्वत्र योगरूपाय भावहीनाय ते नमः। सिद्धिबुद्धिपते तुभ्यं नमः सिंहध्वजाय च गणानां पतये तुभ्यं हेरम्बाय नमो नमः। एकदन्ताय देवाय ह्यनन्ता विभवाय ते विघ्नेशाय महाविघ्ननाशनाय नमो नमः। अपार गुणधाराय दैत्यदानवमर्दिने मनोवाणीमयायैव सर्वरूपाय ते नमः। मनोवाणीविहीनाय योगिभ्यो योगदायिने योगाय योगनाथाय विश्वपाय नमो नमः। मायाधाराय मायायाश्चालकाय नमो नमः। मायाहीनाय सर्वत्र समभावधराय ते अव्यक्ताय नमस्तुभ्यं व्यक्तिमूलधराय च निर्मोहाय समोहाय लम्बोदर नमो नमः। यं स्तोतुं न समर्थाश्च वेदाः साङ्गा महर्षयः योगीन्द्रा ब्रह्म विष्णुवाद्यास्तं किं स्तौमि परात्परम् इत्युक्त्वा पतितः पृथ्व्यां दम्भो भक्तिसमन्वितः तमुत्थाप्य गणाधीश ऊचिवान् भक्तिभावितः। गणेश उवाच त्वया दम्भ कृतं स्तोत्रं मम सन्तोषवर्धनम् यः पठेत् पाठयेत् तद्वा स सर्वं सुखमाप्नुयात् पुत्रपौत्रकलत्रादिधनधान्यप्रदं भवेत्। आधिव्याधिहरं चैव सर्वोपद्रवनाशनम् एककालं द्विकालं वा त्रिकालं सततं तथा यः पठेत् स नरोऽत्यन्तं मम प्रीतिकरो भवेत्। त्वां हन्तुं क्रोधसंयुक्त आगतोऽहं न संशयः अधुना शरणं यातस्ततो हन्मि न निश्चितम्। वरं वरय मत्तस्त्वं यत्त्वच्चित्ते स्थितं परम् स्तोत्रेण भक्तिभावेन सन्तुष्टोऽहं ददामि ते। दम्भासुर उवाच नमस्ते ब्रह्मरूपाय ब्रह्माकार शरीरिणे ब्रह्मणे ब्रह्मदात्रे च गणेशाय नमो नमः। नमस्ते त्रिदशेशाय दैत्यदानवपाय च सर्वत्र योगरूपाय भावहीनाय ते नमः। सिद्धिबुद्धिपते तुभ्यं नमः सिंहध्वजाय च गणानां पतये तुभ्यं हेरम्बाय नमो नमः। एकदन्ताय देवाय ह्यनन्ता विभवाय ते विघ्नेशाय महाविघ्ननाशनाय नमो नमः। अपार गुणधाराय दैत्यदानवमर्दिने मनोवाणीमयायैव सर्वरूपाय ते नमः। मनोवाणीविहीनाय योगिभ्यो योगदायिने योगाय योगनाथाय विश्वपाय नमो नमः। मायाधाराय मायायाश्चालकाय नमो नमः। मायाहीनाय सर्वत्र समभावधराय ते अव्यक्ताय नमस्तुभ्यं व्यक्तिमूलधराय च निर्मोहाय समोहाय लम्बोदर नमो नमः। यं स्तोतुं न समर्थाश्च वेदाः साङ्गा महर्षयः योगीन्द्रा ब्रह्म विष्णुवाद्यास्तं किं स्तौमि परात्परम् इत्युक्त्वा पतितः पृथ्व्यां दम्भो भक्तिसमन्वितः तमुत्थाप्य गणाधीश ऊचिवान् भक्तिभावितः। गणेश उवाच त्वया दम्भ कृतं स्तोत्रं मम सन्तोषवर्धनम् यः पठेत् पाठयेत् तद्वा स सर्वं सुखमाप्नुयात् पुत्रपौत्रकलत्रादिधनधान्यप्रदं भवेत्। आधिव्याधिहरं चैव सर्वोपद्रवनाशनम् एककालं द्विकालं वा त्रिकालं सततं तथा यः पठेत् स नरोऽत्यन्तं मम प्रीतिकरो भवेत्। त्वां हन्तुं क्रोधसंयुक्त आगतोऽहं न संशयः अधुना शरणं यातस्ततो हन्मि न निश्चितम्। वरं वरय मत्तस्त्वं यत्त्वच्चित्ते स्थितं परम् स्तोत्रेण भक्तिभावेन सन्तुष्टोऽहं ददामि ते। ॐ दम्भासुरकृता श्रीगणेशस्तुतिः।